विजय ओम राजराज प्रसन्न साहिने नमो वयं वै श्रवणाय गुरुवे समे कामान् कामकामायमन्यो कामेश्वरो वै श्रवणो दधातु उभेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्म ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरो नमः अन्तःसर्वभूतेषु लोकायां स्वमूर्तिषु त्वं यज्ञस्त्वं मषट्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः वन्दनाभोज्योतिषं ब्रह्मभूर्भुवस्वरः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्म शिवो मया सदा शिवो श्री महागणाधिपतये नमः सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि आत्मरक्षणं यानि यानि पापानि धर्मान्तरकृतानि च तानि तानि प्रक्षन्ति विरक्षणं पदे पदे पापोऽहं पाप कर्माहं पापात्मा पापं भवः त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षगणेश्वर रक्षगणाधिपः श्री महागणाधिपतये नमः आत्मरक्षण नमस्कारान् समर्पयामि सहस्राणि क्रियन्ते अहर्निशं मया दासोऽहं मां मत्वा शृणुत्वं श्री वरसिद्धि विनायक लक्ष्मी गणपति महागणपति देवता व्योम नमः आत्मपूर्वक सर्वपूर्वक नमस्कारं समर्पयामि। क्षमत्वं వీడియోని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి ప్లీజ్.